यां मेधां देवगणः पितरश्चोपासते तया माम् अद्य मेधयाग्ने मेधाविनं कुरु। गुरु ब्रह्मा गुरु विष्णुः गुरुरेव महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। सदाशिव समारंभं शंकराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तां वन्दे गुरु परम्पराम्। परम सम्माननीयः व्यासश्री परिवारस्य महामान्याः सदस्याः, भारतस्य लब्धप्रतिष्ठाः गवेषकाः, आचार्याः, भ्रातरः, भगिन्यश्च। हर्षप्रकर्षस्य अयं विषयः यत् व्यासश्री परिवारस्य ज्ञानगंगा प्रवाह अविरतधारया एव वर्षत्रयात् पूर्वम् आरभ्य अद्यावधि प्रचलितः अस्ति। तत्र काव्यानां शास्त्राणां पर्यालोचनं भवति। इदानीम् अस्माकम् अर्वाचीन काव्यधारा प्रचलति, यत्र प्रायशः ये अर्वाचीनाः कवयः गवेषकाः सन्ति, तेषां कृतिषु कियती गवेषणधारा प्रवृत्ता, कियती च अपेक्ष्यते। अस्मिन् विषये पर्याप्तं पर्यालोचनं भवति। लब्धप्रतिष्ठाः विद्वांसः आगत्य पर्यालोचयन्ति, अस्माकं गवेषकाः अपि मतं प्रयच्छन्ति। एतदर्थं संस्कृत उदयस्य क्षेत्रे इयं ज्ञानधारा महती भवति। ये गवेषणं कुर्वन्ति तेषां कृते, ये तु मार्गदर्शकाः सन्ति तेषां कृते। इदानीं तु सन्धिकालः समागतः, यदा जनाः वस्तुवादं प्रति अविरतं गच्छन्ति, तदा संस्कृतज्ञाः किं कुर्वन्ति? संस्कृतस्य रचनाधारा कीदृशी अस्ति? संस्कृतकविनां मानसिकी चेतना कीदृशी? केयं चेतना या तु समाजस्य परिवर्तनाय परिवर्धनाय च समर्था स्यात्। तस्मिन् विषये अपि चिन्तनस्य कालः समागतः। अद्य अस्माकं प्रिय ज्येष्ठभ्रातॄणां बहूनां मार्गदर्शकानां पाश्चात्यशैलीम् आधारीकृत्य विशेषतया प्रतीकात्मक रचनायां बिम्बवादस्य प्रकाशने येषां महत्वदानं वर्तते, लब्ध यशस्काः सद्य साहित्य एकाडेमी पुरस्कार विजयिनः आचार्यः अरुण रंजन मिश्र महोदय, तेषां काव्येषु गवेषणाधारा इदानीं प्रचलति। अद्य तु एकः मार्गदर्शकः तेषां काव्ये केयं नवीना धारा वर्तते, कवेः दृष्ट्या मार्गदर्शकस्य दृष्ट्या च। यस्तावत् अनुभवी अस्माकं कनिष्ठ भ्राता तिरुपति केंद्रीय संस्कृत विश्वविद्यालयस्य साहित्य विभागीयः आचार्याः भरतभूषण रथ महोदयः एव अद्य अस्माकं सह संयुक्ताः सन्ति। अयं भरतभूषण रथ महोदयः एकः नवीनः स्तम्भः, प्राच्य दृष्ट्या पाश्चात्य दृष्ट्या च संस्कृतस्य गवेषणं, लोक अभिमुखीकरणं, परिपोषणं, संवर्धनं च कर्तुम् अस्य महत् अवदानं वयं पश्यामः। यत्र कुत्रापि भवतु नाम
सर्वेषु क्षेत्रेषु धारावाहिक क्षेत्रेषु भवतु अथवा जगन्नाथस्य चेतनायाः परिप्रकाशे भवतु संस्कृत काव्यानां कविता गोष्ठीषु भवतु यत्र कुत्रापि भवतु नाम तस्य महद्योगदानं वर्तते। अद्य अस्माकं सौभाग्यं ततु आगत्य अस्माकं पुरस्तात् अरुण रंजन मिश्र महोदयानां कृतिषु गवेषणाधारा इति विषयमुदीकृत्य एव स्वकीयं व्याख्यानम् उपस्थापयिष्यामि। अस्माभिः सह संयुक्ताः सन्ति आचार्य प्रमोद चंद्र मिश्र वर्यः। अद्य तैव अस्माकं सभापतयः, तैव संयोजकाः, तैव आशीर्वाददातारः। हरे कृष्ण सत्पति महोदय इदानीं स्टूडियो मध्ये सन्ति एवं मेसेज कृतवन्तः। प्रशान्त महला महोदयः तस्य कनिष्ठ कन्यायाः किमपि कार्यम् तदर्थं बहिरस्ति, आगमिष्यति। अस्तु, वयं तावत् इदानीं कार्यं करिष्यामः। अस्माभिः सह वैदिकाः दुर्गासन रथ महोदयाः एव सन्ति। अस्माकं ज्येष्ठ भ्राता एव, कनिष्ठ भ्राता। अहम् अनुरुन्धे दुर्गासन रथ महोदय एव आदौ स्वकीयं मङ्गलवाक्यम् उपस्थापयतु, तदनन्तरं कार्यक्रमम् अग्रे सारयतु। दुर्गा। श्री गुरुभ्यो नमः। हरिः ओम्। या ते धामानि परमाणि यावमाया मध्यमा विश्वकर्मन्नुते मा सक्षा सखिभ्यो हविषस्वधावः स्वयं योजस्वतन्वं वृधानः वाचस्पतिं विश्वकर्माणमूर्ते मनोजुवं वाजे अद्याहुवेम स नो विषवानिहवो नानि जोषद विश्वसम्भूरवसे साधुकर्मा विश्वकर्मन्हविषावावृधान स्वयं योजस्व पृथिवीमुदद्याम् मुह्यन्त्वन्ये अभितः सपतना इहास्माकं मघवासूरिरस्तु विश्वकर्मन्हविषावर्धनेन तरातारमिन्द्रो मकृणोरयोध्याम् तस्मै विषस्समानमन्दपूर्वीरयमुग्रो विहव्यो यथा सत। हरिः ओम्। अस्तु, धन्यवादाः दुर्गासन रथ महोदयाः। भवतां वैदिक मंगलवाक्येन कार्यक्रमस्य अयम् आरम्भः जातः। इदानीम् अहम् अनुरुन्धे अस्माकं गुरुवराः मार्गदर्शकाः स्मितास्य वदनाः रसशास्त्रैकघनाः महान्तः कवयः योगिनः सर्वेषां कृते आदर्शस्थानीयः आचार्य प्रमोद चंद्र मिश्र महोदयाः अद्य तु ते अध्यक्षं वक्ष्यन्ति। तेषां मुखारविन्दात् वयं तावत् इदानीं स्वागत श्लोकवाक्यं शृण्मः। अस्य उद्देश्यम्, अस्य महत्त्वं च तेषां मुखारविन्दात् शृण्मः। अहम् अनुरुन्धे आचार्याणां चरणकमले यस्ते इदानीं स्वकीयं वाक्यपुष्पाञ्जलिं प्रयच्छन्ति। हंसवधुर्मम मानसे राजतं नित्यं सर्वशुक्ला सरस्वती। परमवन्दनीयाः अस्माकम् अध्यक्षवर्याः, उपस्थिताः सर्वे भारतवर्षस्य प्रसिद्धाः विद्वांसः, अस्माकं परमं सौभाग्यं व्यासश्री नामकम् अनुष्ठानमिदं प्रति रविवासरम् एवं भूतं महनीयं कार्यं कुरुते, यदर्थं सर्वेषां संस्कृतभाषा प्रणयिनां चित्ते कश्चित् अपूर्वः आह्लादः संजायते, यतस्ते सर्वे स्वगृहे उपविश्य समग्रस्य संस्कृतजगतः अपूर्वां विचारधारां शृण्वन्ति। एवं कानिचित् काव्यानि सन्ति येषां नामानि
अद्यापि संस्कृत साहित्ये इतिहास ग्रंथेपि नागतानि, किन्तु तादृशाः कवितल्लजाः कथं काव्यानि रचयन्ति, तत्र साम्प्रतिके काले गवेषणा कीदृशी स्यात्, तदर्थम् अपूर्वोऽयं प्रयासः व्यासश्रीपक्षतः यथाकालं प्रारभते कार्यम्। समग्र भारतवर्षस्य विद्वांसः स्वगृहे उपविश्य कुत्रापि अगत्वा धनव्ययम् अकृत्वापि संस्कृत काव्यामृत रसास्वादनं कुर्वन्ति, विचारामृतं पिबन्ति। एवं भूतं सौभाग्यं यदनुष्ठानं प्रयच्छति तस्य कृते किं वा वयं वदिष्यामः। तादृशस्य अनुष्ठानस्य अस्माकम् अध्यक्षपादाः आचार्याः हरे कृष्ण शतपथी महोदयाः, तेषां प्रसंगतः अद्य वयं स्वागतं कुर्मः। प्रशासनधुरीणानां कवीनां शुद्धचेतसां सादरं स्वागतं कुर्वे श्रीहरे कृष्ण धीमताम्। प्रशासनधुरीणाः अस्माकम् अध्यक्षपादाः। अनेकेषु विश्वविद्यालयेषु एते कौलपत्यम् अवहन्। तत्र जानि जानि कार्याण्यपि जातानि तानि अद्यापि जाज्वल्यमानानि सन्ति। वयं पश्यामः एते यथा प्रशासनधुरीणाः तथा कवयः एतेषां भारतायन विश्वायन महाकाव्यादिकं प्रथते वयं जानीमः। पुनः शुद्धचेतसः इमे आचार्याः अस्माकं सर्वेषां मार्गदर्शकाः। एवं भूतं यत् अनुष्ठानं सम्प्रति प्रचलति, यदनुष्ठानपक्षतः शतकाव्यव्याख्यानमाला संजायते। अद्य तस्य द्वितीयभागस्य 94तमः अंशः। तस्मिन् 94तमे भागे वयं वर्तामहे, यत्र आचार्य अरुणरंजन मिश्र शर्मणां कृतिषु गवेषणाधारा कीदृशी स्यात्, कीदृशी चास्ति, तस्य काव्य महिमा कीदृशो वर्तते, तदेव वयं श्रोष्यामः। एते अरुणरंजन मिश्र शर्माणः तेषां पितृपादाः महान्तः कवयः। मन्ये तेषां पितृपादानां या कवि प्रतिभा सा एव एतेषु संक्रांता। यद्बलात् इमे एवं भूतानि अपूर्वाणि काव्यानि कुर्वते, यदर्थं संस्कृते केंद्र साहित्य अकादमी पुरस्कारं लब्धवन्तः। तादृशानां कविपुंगवानां प्राच्य पाश्चात्य विचारदृष्टि संपन्नानां काव्यानि कीदृशानि सन्ति, तत्र स्वरूपं कीदृशं स्यात्, काव्यस्य तत्र च गवेषणा कीदृशी भवेत्। एतेषु सर्वेषु विषयेषु अद्य भारतभूषण रथमहोदयाः आलोचनां विधास्यन्ति। आधारपुरुषाः, वयं तेषां स्वागतं कुर्मः। अस्मिन् अवसरे सुमेधसञ्चारुणरञ्जनानां विमर्शनार्थं च समागतानां सुस्वागतं स्वागतमत्र कुर्वे विद्यावतं भारतभूषणानां। वयं तेषां स्वागतं कुर्मः। अरुणरंजन मिश्र शर्मणां
काव्यादि विषये आलोचना अस्माकं श्रुतिपथं आगमिष्यति। सर्वेषां कवीनां यज्जन महत्वं तन्महत्वं व्यासश्री परिवार पक्षतः प्रति रविवासरं आलोच्यते। न केवलं आलोच्यते, न केवलं वयं शृण्मः, अपितु प्रसिद्धानां विदुषां यानि वचनानि भवन्ति तान्यपि सुरक्षितानि सन्ति। अतः यूट्यूब मध्ये यदा जः कोऽपि यस्मिन्नपि काले एतत् सर्वं श्रोतुं ज्ञातुं च इच्छावान् भवेत्, सोऽपि एतत् प्राप्तुं शक्नुयात्। एतदस्ति परमं वैशिष्ट्यम् अस्यानुष्ठानस्य। तत्र मूलभूताः के वयं पश्यामः। अस्माकम् अध्यक्षपादाः येषां दूरदृष्ट्या एवं भूतं कार्यं प्रचलति, परन्तु तेषां दक्षिणहस्तरूपेण कार्याणि सम्पादयन्ति अस्माकं समन्वयकवर्याः बुद्धेश्वरसरङ्गिनः, येषां अक्ष्णोः निद्रा कदापि नास्ति। अद्य रविवासरः गतः, आगामि रविवासरे के भविष्यन्ति वक्तारः, के भविष्यन्ति आलोचकाः, समालोचकाः। एतद्विषये तेषां सर्वदा चिन्ता धावत्येव, तदर्थं निद्रा नास्ति। अतः ते प्राणदातारः भवन्ति अस्यानुष्ठानस्य। प्रति रविवासरं यथाकालं नवीनान् कवीन्, नवीनान् रचयितॄन्, नवीनान् विमर्शकान् आनीय अस्माकं पुरतः स्थापयन्ति। अतः तादृशानां बुधवर्याणां समन्वयक महाभागानां वयं स्वागतं कुर्मः अस्मिन् अवसरे। समन्वयकवर्याणां व्यासश्री प्राणदायिनां सादरं स्वागतं कुर्वे बुद्धेश्वर षडङ्गिना। पुनश्च वयं पश्यामः अत्र प्रति रविवासरं यथाकालं महान्तः विद्वांसः भारतवर्षस्य संसक्ताः भवन्ति व्यासश्री कार्यक्रमे। अद्यापि अनेके विद्वांसः संसक्ताः सन्ति, तेषां वयं सर्वेषां स्वागतं कुर्मः। व्यासश्री सक्त विद्वांसो राजन्ते जे सभास्थले, तेषां सुस्वागतं कुर्वे सभारम्भे मुहुर्मुहुः। मुहुर्मुहुः वयं तेषां सुस्वागतं कुर्मः। उपस्थितानां विदुषां सर्वेषाम् एतदर्थं यत् तेषामेव समुपस्थित्या अस्माकम् अनुष्ठानस्य शक्तिः वर्धते, उत्साहः प्रवर्धते। सर्वे आलोचकाः यथासाध्यं वक्तुं प्रयतन्ते। वयं सर्वे तत्र परमानन्दम् अनुभवामः। नाधिकं किमपि वक्तव्यमस्ति। एवं भूतस्य महनीय कार्यक्रमस्य अग्रसञ्चालनं भवतु। एतदेव उक्त्वा विरमामो वयं। जयतु भारतं, जयतु संस्कृतम्। अस्तु, अस्माकं प्रशान्त महला महोदया समागताः सन्ति। एतु कार्यक्रमम् इदानीं चालयिष्यन्ति। प्रशान्त। अद्य तु महान्तः साहित्यिकाः सन्ति। आचार्याः धर्मानंद राउत महोदयः, गतिकृष्ण महोदयः, तत्र प्रमोद सर, सत्यभाई सत्यसुन्दर सर। अस्तु अस्तु, अग्रे चालयति। इदानीं तु अस्माकं सत्पति महोदयाः नागमिष्यन्ति। ते तु स्टुडियो मध्ये रेकर्डिंग कुर्वन्ति। साक्षात् भरतभूषण महोदयानां नमः। अस्तु, तर्हि वयं प्रकृतम् अनुसरामः। अस्माकं सर्वे श्रुतवन्तः। अस्माकम् आचार्याः प्रमोद चंद्र मिश्र महोदयः कथं श्लोकमाध्यमेन अत्र उपस्थितेभ्यः सर्वेभ्यः
स्वागतं कृतवन्तः इति हेतोः व्यासश्रीपरिवारपक्षतः तेषां चरणकमलयोः साधुवादं कृतज्ञतां विनिवेदयामि। तर्हि अद्य अस्माकम् आलोच्य विषयः वर्तते अरुणरञ्जन मिश्र कृतकाव्येषु गवेषणाधारा। अत्र ये आधारपुरुषरूपेण राराजन्ते ते अस्माकं समेषां परिचिताः, अस्माकं कनिष्ठ भ्रातृकल्पाः भारतभूषण रथमहोदयाः अस्माभिः सह संयोजिताः सन्ति। तेषां विषये अधिकम् अहं किमपि न वच्मि, यतोहि तेषाम् उपस्थापनमेव तेषां परिचयः भविष्यति। इतः पूर्वम् अस्माभिः श्रुतं तेषां वाग्मिता कथं ते उपस्थापयन्ति अस्मिन् विषये भवन्तः सर्वे जानन्ति इति हेतोः अहं साक्षात् गच्छामि भारतभूषण रथमहोदयान् प्रति। कृपया भवन्तः भवतां विषयम् उपस्थापयन्तु। आचार्यः। ओम श्री परमात्मने नमः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्याम जगन्नाथाय ते नमः। महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्रस्य अयं कश्चन अभिनव कार्यक्रमः। एतस्मिन् शुभेस्मिन् कार्यक्रमे ये उपस्थिताः सन्ति तत्रापि विशेषतया अस्य परिवारस्य ये पृष्ठपोषकाः अध्यक्षाः आचार्याः अस्माकं गुरवः मान्याः प्रोफेसर हरेकृष्ण शतपथि महोदयाः, तेषां कृते प्रणामाञ्जलिं सर्वादौ समर्पयामः। एवं इदमिदानीम् अत्यन्तं तत्र काव्य पठन पुरस्सरं प्रस्तावनां दत्तवन्तः, तथा च तेषाम् आशीर्वचोभिः वयं सर्वेपि उपकृताः आचार्याः प्रोफेसर प्रमोदचन्द्र मिश्र महोदयाः, तेषां कृते अहं प्रणामाञ्जलिं समर्पयामि। एवं यथा आचार्याः उक्तवन्तः एतस्य कार्यक्रमस्य प्राणदातारः भवन्ति प्रोफेसर बुद्धेश्वर षडङ्गी महोदयाः, तेषां कृते अहं विशेषतया तत्र मम प्रणामकुसुमाञ्जलिं समर्पयामि। सन्ति अत्र संयोजकाः अत्यन्तं विनयपुरुषाः आचार्याः प्रोफेसर प्रशांत कुमार महला महाभागाः, तेषां कृते मम नमस्कारान् समर्पयामि। एवं वैदिकपुरुषाः दुर्गाशरण रथमहोदयाः अत्र वर्तन्ते। अन्ये महान्तः विद्वांसः यथा अस्माकं विश्वविद्यालयस्य अस्माकं ज्येष्ठभ्रातरः मान्याः प्रोफेसर शरणाचार्य महोदयाः, आचार्यः धर्मानंद राउत महोदयाः, तथा अन्ये छात्राः विशेषतया छात्रबान्धवाः अस्माकं विश्वविद्यालयस्य तथा च कोलकाता नगरस्य एवमेव विविध विश्वविद्यालयानाम् अध्यापकाः अपि अत्र सन्ति दृश्यते गणे। अतः तेषां सर्वेषां कृते अहं प्रणामाञ्जलिं समर्पयामि। अहं तु कनिष्ठः अस्मि, तथापि आचार्याणां बुद्धेश्वर षडङ्गी महोदयानां मयि स च विश्वासः वर्तते। भवान् किञ्चित् वदतु। तत्र कारणं भवति मम अधीने आचार्याणाम् अरुणरञ्जन मिश्र महोदयानां कार्ये गवेषणद्वयं जातं, तत्र शोधप्रबन्धद्वयं समर्पितमस्ति। एकं तु तत्र तेषां नेत्रप्रान्ते निस्पन्दसमयः इत्यस्मिन् काव्ये, अन्यदेकमासीत् तव जबाधर कुसुमरेखासु इति एकं काव्यं तेषां वर्तते। तदुपरि एकं कार्यं कृतमस्ति। अन्यदेकमासीत् तत्र प्रोफेसर अरुणरञ्जन मिश्र महोदयानां संस्कृत साहित्यं प्रति योगदानं, तत्तु बहु प्राचीनमासीत्, प्राय वर्षत्रयं जातम्। एवं एतस्मिन् तत्र ग्रन्थे विशेषतया न तु एकः ग्रन्थः अपि च त्रिषु ग्रन्थेषु किञ्चित् अध्ययनं मया कृतमस्ति। अतस्तावत् तस्मिन् विषये आचार्यः षडङ्गी महोदयाः जानन्ति इति हेतोः माम् एतादृशं कार्यं कर्तुं तेषां तत्र उपदेशः आसीत्। तत्र विशेषतया कश्चन कविः तदा तस्य प्रसिद्धिः भवति, तत्र कारणद्वयं भवति। एकं तु कारणं भवति तस्य कवित्वम्, अन्यदेकं कारणं भवति तस्य व्यक्तित्वं। कविः यदि उत्तमः मनुष्यः न भवति तर्हि तस्य काव्ये जनानां रुचिः न भवति। अपि च कवेः काव्यं तस्य व्यक्तित्वं तत्र आधारीकृत्य एव भवति। स एव कविः भवति यस्य व्यक्तित्वं सुन्दरं भवति। कश्चन अनुत्तमः जनः सः कदापि कविः भवितुं नार्हति। अतः आचार्यः अरुणरञ्जन मिश्र महोदयाः तेषां व्यक्तित्वं यथा तेषां कवित्वमपि तथा। अतस्तावत् तत्रापि विशेषतया
एतैः ऐषमः केन्द्र साहित्य अकादमी पुरस्कारेण पुरस्कृता वर्तन्ते। तत्रापि वैशिष्ट्यं किं नाम एतावत् पर्यन्तं छन्दरहितं काव्यं कदापि केन्द्र साहित्य अकादमी पक्षतः पुरस्कृतं नासीत्। प्रप्रथमवारं छन्दरहितं संस्कृत काव्यम् एकादमी पक्षतः तैः पुरस्कृतं। तत्तु ऐतिहासिकम् एतद् भवति, यतः पूर्वं केवलं छन्दबद्धं काव्यमेव पुरस्काररूपेण तत्र जूरी मेम्बर्स् ये भवन्ति ते चयनं कुर्वन्ति स्म। ऐषमः विलक्षणं भवति एतत्। अपि च एतस्य आवश्यकता महती आसीत्। बहवः सम्प्रति समग्रे भारते भारतात् बहिरपि मुक्तकं काव्यं लिखन्ति, अपि च तत्र भावः अत्यन्तं सुदृढो भवति, अत्यन्तं समीचीनं काव्यं तत्र आगच्छति सम्प्रति साहित्य संस्कृत साहित्य जगति। परन्तु तस्य गणना यदि विद्वद्भिः न क्रियते तर्हि कदाचित् मनसि दुःखं भवति कवीनां ये आधुनिकं काव्यं रचयन्ति। अतः तद् दुःखं सम्प्रति दूरीकृतवन्तः आचार्याः अरुणरञ्जन मिश्र महाभागाः इति। तेषां कृते वयम् अवश्यं अस्मिन् पटले तत्र धन्यवादान् समर्पयामः। अपि च साहित्य अकादमी कृते ये तावत् अस्य मार्गदर्शकाः सम्प्रति अकादम्याः वर्तन्ते तेषां कृते अपि अस्माकं पक्षतः तत्र वयं धन्यवादान् समर्पयामः। एवम् इमे आचार्याः यदा वयं तेषां विषये किञ्चित् चर्चयामः, तेषाम् आलोचनं कुर्मः, तेषां काव्यानाम् आलोचनं यदि कुर्मः तर्हि ते कुत्र सन्ति, सम्प्रति यद्यपि ते सेवानिवृत्ताः परन्तु विश्वविदित विश्वभारती शान्तिनिकेतन विश्वविद्यालये संस्कृत विभागे इमे मिश्र महाभागाः तत्र आचार्यरूपेण संस्कृत विभागे कार्यं कृतवन्तः। महान्तः विद्वांसः इमे। तत्रापि बौद्ध साहित्ये सेंटर ऑफ बुद्धिस्ट स्टडी इति यदस्ति तत्र एतेषां महत् योगदानं वर्तते। एते एकवारं माम् उक्तवन्तः यत् तत्र बुद्धिस्ट स्टडी यदस्ति तत्र तथा कार्यं मध्ये स्थगनम् आसीत्, शिथिलता आसीत्, परन्तु एतेषां गमन समनन्तरमेव बहुविधं कार्यम् एतैः कृतं वर्तते। अतः आचार्यः अरुणरञ्जन मिश्र महोदयाः तेषां व्यक्तित्वं, तेषां कवित्वं, तेषां तत् न तु केवलम् अस्माकं भारतीय अपि च भारतस्य साहित्ये अपि च विश्वसाहित्ये तेषां सम्यक् अवगाहनं वर्तते। इदानीं तेषां काव्यं यत् केन्द्र साहित्य अकादमी पुरस्कृतमस्ति तत् काव्यं शून्ये मेघगानम् इति काव्यं तत्र विश्वसाहित्यं परिलक्ष्यते। विश्वस्य विविध साहित्यं, विविध कवीनां रचनाधारा कथं वर्तते इति तादृशं साहित्यम् एते भारतीय साहित्ये विशेषतया संस्कृत साहित्ये उपनिबद्धवन्तः इति तत्रापि किञ्चित् वैशिष्ट्यम् अस्माभिः परिलक्ष्यते। अतः खलु एतादृशं छन्दरहितं काव्यं सम्प्रति केन्द्र साहित्य अकादमी पुरस्कारेण पुरस्कृतं वर्तते। इमे महाभागाः विशेषतया रवीन्द्रनाथ टैगोर महोदयानां काव्यशैलीं दृष्ट्वा एते प्रभाविताः वर्तन्ते। अतः यदा वयं काव्यं तेषां पठामः तदानीं तेषां काव्येषु बहुत्र रवीन्द्रनाथ टैगोर महोदयस्य यत् योगदानं गीताञ्जलि प्रभृतिषु वर्तते तादृशं समानमेव परिलक्ष्यते। ओडिशा यथा आचार्याः अस्माकं गुरुपादाः प्रमोदचन्द्र मिश्र महाभागाः उक्तवन्तः इमे एतेषां पितृपादाः महान्तः कविप्रवराः आसन्। अतः तेषां प्रभावः एतेषाम् उपरि वर्तते। ओडिशा राज्यस्य खोर्धा मण्डल अन्तर्गते भगवानपुर शासने 1959 तमे संवत्सरे एते जन्म लब्धवन्तः। एतेषां पितृचरणाः भवन्ति लक्ष्मीधर मिश्र महाभागाः, मातरः भवन्ति पंकजनी मिश्र महाभागाः। इमे आचार्याः 1982 तमे संवत्सरे उत्कल विश्वविद्यालये भुवनेश्वरे एमए उपाधिं सम्प्राप्य तदनन्तरं पूना विश्वविद्यालये एमफिल पीएचडी प्रभृति तत्र एतत् सर्वं तैः तत्रैव कृतं वर्तते। एतेषां गुरवः भवन्ति विशिष्ट नारायण झा VN झा महोदयाः। ते महान्तः नैयायिकाः, महान्तः विद्वांसः, उज्ज्वला झा महाभागाः अपि वर्तन्ते। अतः तेषां साक्षात् मार्गदर्शने इमे न्यायशास्त्रं, साहित्यशास्त्रं तथा च व्याकरणशास्त्रम् अपि अधीतवन्तः। एतेषाम् एकम् अत्यन्तं प्रसिद्धं पुस्तकं वर्तते कंटेम्पररी राइटिंग इन ओडिशा। तत्र बहूनां कविप्रवराणां, बहूनां समालोचकानां, विदुषां
तत्र संग्रहणं कृत्वा तेषां काव्यसंग्रहणं तेषां तत्र जीवनवृत्तान्तमेते तस्मिन् ग्रन्थे रचितवन्तः। यद्यपि अयं ग्रन्थः आङ्ग्लभाषया अस्ति, परन्तु अतीव उपादेयः ग्रन्थः वर्तते। उत्तराधुनिककालस्य मूर्धन्यभूतः कविपण्डितः अयं भवति आचार्यः अरुणरञ्जनमिश्रमहोदयः। तस्य ग्रन्थचतुष्टयं यद् वर्तते अतीव प्रसिद्धि तत्र अत्यन्तं प्रसिद्धं वर्तते। एकं भवति तव जबाधर मन्मय रेखासु, अन्यदेकं भवति नेत्रप्रान्तनिस्पन्दसमयः, तदनन्तरं शून्ये मेघगानम् इति काव्यं भवति यत् अधुना इदमिदानीमेव साहित्य अकादेमी पुरस्कारेण पुरस्कृतं। तथैव करोना कम्पशतकम् इति एकमपि शतककाव्यम् एतैः विरचितमस्ति। सम्पूर्णं काव्यचतुष्टयमपि मम पार्श्वे वर्तते। एतेषां काव्ये विशेषतया जीवनदर्शनम् अस्माभिः द्रष्टुं शक्यते। तत्र जीवनस्य वास्तवतत्त्वं वयं जानीमः यत् साहित्यं भवति समाजस्य दर्पणः। सामाजिकं तत्त्वमेव साहित्ये विशेषतया परिलक्ष्यते। वयं प्रसिद्धकवीनां काव्येषु अपि द्रष्टुं शक्नुमः अतिशयोक्ति अलङ्कारः, परन्तु एतेषां किञ्चित् वैचित्र्यं भवति। एते अतिशयोक्ति अलङ्कारः सर्वथा न गच्छन्ति। एते वास्तवत्वं वास्तविकतां प्रदर्शयन्ति। जीवनस्य जञ्जालं, जीवनस्य चिन्तनं, जीवनस्य स्वरूपं, जीवनस्य लक्ष्यं, जीवनस्य स्खलनत्वं, यदा जीवनं कदाचित् स्खलितं भवति तदपि एतेषां काव्ये अस्माभिः विशेषरूपेण द्रष्टुं शक्यते। एवमेव एतेषां काव्ये प्रेम्णः वास्तवं स्वरूपं, कथं जनाः तत्र प्रेम्णा जीवन्ति इति विषयः एतेषां काव्यस्य अन्यदेकं वैचित्र्यं। वैदिककालादारभ्य पुराणकालपर्यन्तं तत्र प्रेम कथम् आसीत् इति, प्रेम्णः यत् स्वरूपं तत्र वैदिकसूक्तेषु वा भवतु, उपनिषत् तत्र मन्त्रेषु वा भवतु, एवमेव पुराणे तु तादृशं तत्त्वं बहु वर्तते। एतत् सर्वमपि भारतीयं साहित्यं, वैदिकसाहित्यं, प्राचीनं साहित्यम् एतेषाम् आधुनिकसाहित्ये अत्यन्तं तत्र स्वच्छरूपेण सङ्गच्छते इति कश्चन विशेषं वैशिष्ट्यम् एतेषां साहित्ये परिलक्ष्यते। आधुनिकं साहित्यं नाम न तु केवलम् आधुनिकं, तत्र आधुनिके अपि प्राचीनतायाः यत् अयं यः समाहारः वर्तते तदेव भवति एतेषां साहित्यस्य अन्यदेकं वैशिष्ट्यम्। तत्र अस्माकं विषयः भवति यत् प्रोफेसर् अरुणरञ्जनमिश्राणां काव्यकृतिषु गवेषणाधारा। यदा वयं गवेषणाधारायाः विषये चिन्तयामः तर्हि साम्प्रतिके समये गवेषणायाः या धारा वर्तते, अस्माकं यतः अनेके शोधछात्राः अत्र सन्ति, अग्रिमे काले ते स्वकीयं शोधपत्रं वा शोधप्रबन्धं तत्र समर्पणं करिष्यन्ति। अतः तेषां कृते एषा सूचना भवति। सम्प्रति यूजीसी पक्षतः, विश्वविद्यालय अनुदान आयोग पक्षतः गवेषणायाः विषये यत् वैशिष्ट्यं भवति तत्तु भवति, एकं तु भवति साहित्यकम् अध्ययनं, तद् भवति एव। भावः कथमस्ति, भाषा कथमस्ति कवेः काव्ये, तच्चिन्तनं तु भवति। तदुपरि गवेषणा तु भवति एव। आलङ्कारिकम् अध्ययनं, छन्दः, गुणः, रसः, रीतिः, ध्वनिः एतेषां विषये तु गवेषणा भवति एव। अतः साहित्यकम् अध्ययनम्, आलङ्कारिकम् अध्ययनम् अस्माकं प्राचीना परम्परा वर्तते। तां परम्परां त्यक्तुं वयं न शक्नुमः, परन्तु तया परम्परया सह इतोपि नूतन कश्चन विषयः यूजीसी पक्षतः निर्धारितो वर्तते, स च भवति सामाजिकम् अध्ययनम्। यावत् पर्यन्तं कश्चन गवेषकः सामाजिकम् अध्ययनं न करोति तावत् पर्यन्तं साहित्यं अतः साहित्यं तदा समाजस्य दर्पणः भवति यदा कश्चन गवेषकः तदुपरि तत्र करोति सामाजिकम् अध्ययनम्। अतः यूजीसी पक्षतः, विश्वविद्यालय अनुदान आयोग पक्षतः अयं कश्चन नियमः वर्तते, सामाजिकम् अध्ययनम् अवश्यं भवद्भिः करणीयं भवति। एवमेव सांस्कृतिकम् अध्ययनम् अपि वैशिष्ट्यं धरति। सम्प्रति भारतवर्षस्य संस्कृतिः वयं यदा पश्यामः हरिदत्तशर्मणां वैदेशिकाटनमहाकाव्यं, वैदेशिकाटनमहाकाव्ये विश्वस्य वृत्तान्तः अत्र वर्तन्ते। अरविन्द तिवारी महोदय, तेषाम् एकं काव्यं मया पठितं,
तेषां काव्ये अपि सम्पूर्णं सांस्कृतिकं चित्रं गंगा नदी भवतु अथवा हिमालयस्य वर्णनं वा भवतु एवं भारतस्य विविध तत्र वर्णस्य विविध वर्गस्य संस्कृतिः अत्र सम्मिलिता वर्तते। भारत अरविन्द तिवारी महोदयेन ह्यः 2020 इत्यत्र भारतस्य विजयो जातः, तदधिकृत्य अपि रचना कृता। संस्कृतस्य दैनन्दिन जीवनस्य रचना अपि प्राप्यते इदानीं। महान् आनन्दः, धन्यवादः अरविन्द तिवारी महाभागः। अतः एवं क्रमेण अस्माकं प्रमोद चन्द्र मिश्र महाभागाः वर्तन्ते, तेषां बहुविधं तादृशं साहित्यम् अस्ति। समुद्रशतकं, ते समुद्रस्य तीरे छात्रैः सह उपविश्य समुद्रशतकं रचितवन्तः। घण्टाद्वये एकं शतकं काव्यं तैः विरचितमस्ति अस्माकम् अध्ययनसमये जगन्नाथ संस्कृत विश्वविद्यालय। अतः तादृशी परंपरा, बलिष्ठा परंपरा अपि अस्माकं भारते अस्माकं संस्कृत साहित्ये वर्तते। सम्प्रति किञ्चित् एतेषां साहित्यं प्रति वयं गच्छामः। अरुणरञ्जन मिश्र महोदयानां साहित्यं कीदृशं वर्तते, अनेके विद्वांसः अत्र तदर्थं समुपस्थिताः सन्ति। केन्द्र साहित्य अकादेमी पुरस्कारेण पुरस्कृतम् इदं काव्यं मुक्तकं काव्यं वर्तते। कीदृशं मुक्तकं तत्र विरचितम् इति श्रोतुं बहवः अत्र समागताः। अत्र विशेषतया एकं काव्यं मया एकं काव्यमिति कविता इति वक्तुं शक्यते। मधुलुब्धस्य मङ्गलाचरणम् इति एका कविता वर्तते। तत्र कविः कथं वर्णयति, चित्रपतङ्गस्य चरित्रं वर्णयति। यथा मया उक्तं, तत्र परिवेशचिन्तनं, सामाजिकं चिन्तनं, सांस्कृतिकं चिन्तनं, विविध वैशिष्ट्य विमण्डितं भवति एतेषां काव्यम्। एकस्मिन् चित्रपतङ्गे अपि इमे महाभागाः तत्र विश्वस्य तत्त्वं, विश्वस्य महद्दार्शनिकं तत्त्वम् अत्र स्थापितवन्तः। नाम इदं भवति मङ्गलपद्यं तेषां। मङ्गलपद्ये एतादृशं, तत्र मङ्गलपद्ये कश्चन कविः सर्वथा बहु सञ्जतः भवति। सः देवं यदा वन्दनं करोति तस्य वन्दनस्य प्रक्रिया भिन्ना भवति। परन्तु एतेषां प्रक्रिया कथमिति भवन्तः शृण्वन्तु। कथमेते वदन्ति, अहं मधुचौरः क्षुद्रश्चित्रपतङ्गः गन्धमुग्धो रङ्गकीटः, हे पुष्पवृक्षाणां प्रभो तुभ्यं मम कोटि प्रणामः। मदर्थं त्वया निर्मितं वर्णीलपुष्पाणां राज्यं, मदर्थं सज्जिता मधुदिग्धाः स्वप्नाः, स्पर्शलिप्सा मदनविलासः। तर्हि अत्र नूतनतया ये शोधछात्राः सन्ति तेषां सन्देहः भवति, अरे अत्र किं मङ्गलम्, अत्र मङ्गलपद्यं नमस्कारात्मकं वा वस्तुनिर्देशात्मकं वा अथवा आशीर्वादात्मकं मङ्गलं कथं वा वयं स्वीकर्तुं शक्नुमः? नहि, अत्र ध्वनिः वर्तते। अत्र किमस्ति, एकः क्षुद्रः चित्रपतङ्गः अपि सः कथयति, हे पुष्पवृक्षाणां प्रभो मदर्थं त्वया निर्मितं वर्णीलपुष्पाणां राज्यं। सः कथं भगवती तत्र आत्मसमर्पणं करोति चित्रपतङ्गः। यदा वर्णीलपुष्पाणां राज्यं केवलं मदर्थमेव निर्मितम् इति सः सम्बोधयति। पुष्पं किं केवलं चित्रपतङ्गस्य कृते? नहि, पुष्पं तु विश्ववासिनां कृते, पुष्पं तु नागरिकाणां कृते। प्रत्येकमपि जीवविशेषः भगवतः तत्र सृष्टेः अधिकारी भवति। परन्तु अयं तावत् चित्रपतङ्गः तथा भगवन्तं प्रणमति, तथा विश्वासः भगवती तस्य वर्तते। सः कथयति, हे पुष्पवृक्षाणां प्रभो मदर्थं त्वया निर्मितं वर्णीलपुष्पाणां राज्यम्। इदं यत् पुष्पराज्यं वर्तते तस्य कारणं केवलम् अहमेव भवतां दृष्टौ, न तु एतस्य कृते अधिकारी अन्यः कोऽपि अस्ति। मदर्थमेव भवता एतत् सर्वं कृतमिति साक्षात् सः कथयति। कवेः भावः कथं पश्यन्तु। पुनः सः कथयति, त्वया दत्ता मह्यं ऋतुलोला प्रीति मुग्ध दृष्टिः पुष्पवीणा श्रवणा बबोधन दक्षता अहं च तव सृष्टि प्रपंचे प्रभो पुनः पुनः सर्जनस्य दूतः तवैव सेवायां नियुक्तः स्वयमपि सुन्दरस्य विनिद्र सेवकः मामां मुख्यं देहि प्रभो
अत्रैव भवति ध्वनिः कथयति मां मोक्षं देहि प्रभो काङ्क्षेऽहं चिरबन्धनं ताभिः पुष्पकामिनीभिः सह काङ्क्षे तव शोणसृष्टिरमृतावस्थानं ममापि च जन्म जन्मान्तरं यावत् ममापि च जन्म जन्मान्तरं यावत्। अत्र पश्यन्तु यथा आदिशंकराचार्यः कथयति पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरे शयनं यह संसारे खलु दुस्तारे कृपया पाहे पाहे मुरारे। परंतु अत्र कविः किं कथयति मां मोक्षं देहि सः मोक्षं नेच्छति किमिच्छति काङ्क्षेऽहं चिरबन्धनं ताभिः पुष्पकामिनीभिः सह। पुनः कथयति पुनः पुनः सर्जनस्य दूतरूपेण अहं च तव सृष्टि प्रपंचे प्रभो तवैव सेवायां नियुक्तः पुनः पुनः सर्जनस्य दूतः। सः पुनः पुनः आगन्तुम् इच्छति सः मोक्षं नेच्छति। कविः यत्र सम्पूर्णतया समर्पित भावनया नमस्कारात्मकं मंगलमेव आचरते कथयति यत् हे प्रभु यः वस्तुतः यः मनुष्यः जीवने उत्तमं कार्यं करोति यः सर्वथा अन्यस्य मंगलम् इच्छति यस्य बुद्धि कलुषिता नास्ति सः यदि बारंबारं जन्मग्रहणं करोति का हानिः। तादृशः एव जनः अपेक्षते संसारे यः समाजे आगत्य किञ्चित् कार्यं करिष्यति समाजस्य सेवां करिष्यति। मूर्खाः भ्रष्टाचारिणः समाजं प्रति आगत्य को लाभः। कविः कथयति अहमेकः जीवः अहमेकः तत्र अत्यन्तं समाजसेवकः वर्तते अतः मम आगमनम् अपेक्षते मां मोक्षं देहि मम मोक्षनापेक्षते काङ्क्षेऽहं चिरबन्धनं प्रभो तब त्वया सह मम चिरबन्धनं भवतु तेनैव विश्वस्य मङ्गलं भवति। अतः तादृशं चिन्तनं कवेः भवति। यथा मया उक्तम् आधुनिक काव्य रचना परम्परायाः किंचित् वैचित्र्यम् एतेषां काव्ये परिलक्ष्यते। एवमेव कविः पुनः कथयति अपरम् एकं काव्यम् अन्यां कवितां प्रति गच्छामः। तत्र कविः कथयति जानेऽहं प्रभो तव नीलज्योतिषामणुमात्रं मम आत्मा तव श्यामघन हृदयस्य कणमात्रस्यैव प्रेमावतारोऽहं तवैव छाया तवैव इच्छया भ्रमामि अहं पुष्पात् पुष्पान्तरं हृदयात् हृदयान्तरं तेनैव च पश्यामि तव सृष्टेः प्रसारम् आत्मनश्चित्र रूपं च। अतः सः चित्रपतङ्गः अत्यन्तं समर्पित भावनया कथयति अय्यो तत्र मम बारंबारम् अत्रैव आगमनं भवतु इह जन्मनि जन्मनि अत्रैव मम तत्र जन्म भवतु मृत्युः भवतु पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरे शयनम् इति भावना अत्र नास्ति। अत्र भावना भवति पुनः पुनः आगमनं भवतु इति। एवमेव यदा वयम् एतादृशं पद्यं पठामः तदानीम् अत्र विशेषतया अर्थान्तरन्यासालङ्कारः वर्तते। अत्र एकं तु अस्ति अयं भवति कविः वस्तुतः एकः तत्र प्रेम अस्य कवितायां विशेषतया प्रेम भावना वर्तते। तत्रापि शृङ्गारस्य भेदद्वयं वर्तते संभोग शृङ्गारः विप्रलम्ब शृङ्गारः। परन्तु कविता अस्य काव्ये तावत् विप्रलम्ब शृङ्गारः विशेषतया परिलक्ष्यते। तत्र विप्रलम्बस्य पूर्वरागः मानः प्रवासः करुणा इति क्रमेण यः चत्वारः भेदाः सन्ति तत्र चतुर्षु भेदेषु करुणा विप्रलम्भः अस्य काव्ये विशेषतया परिलक्ष्यते। एवमेव उपमा अर्थान्तरन्यास काव्यलिङ्गं रूपक प्रभृतयः अलङ्काराः तथा च तत्र प्रसाद गुणः एवमेव विविध काव्यतत्त्वं शत्रध्वनिः भवतु। विशेषतया अस्य काव्ये भावध्वनिः यदि अनेन क्रमेण वयम् आलोचयामः अलङ्कारध्वनिः रसध्वनिः तथा च वस्तुध्वनिः तर्हि अलङ्कारध्वनिः अस्य काव्यस्य महत्त्वं वर्धयति। एवमेव एतस्य काव्ये अन्यदेकं वैशिष्ट्यं भवति कविः भवति विशेषतया भगवती तस्य भक्तिः विश्वासः वर्तते। प्रेमशीला इति एका कविता वर्तते। तत्र कविः कथयति शालग्राम शीलानां विषये कवेः वर्णनं तत्र कथयति स्रोतसी स्रोतसी बहुदूरम् आगता एताः शीलाः वर्तुलाः शालग्रामरूपाः। कविः कथयति स्रोतसी हिमालयस्य तत्र विशेषतया हिमालय प्रदेशे एव ये शालग्रामः ये प्रस्तरखण्डाः सन्ति ते प्रस्तरखण्डाः
गंगायाः स्रोतसी आगत्य आगमनं कृत्वा अनन्तरं शालग्रामरूपाः भवन्ति। तत्र विशेषतया नेपाल प्रदेशे गण्डकी तीरे शालग्रामाणां दर्शनम् अस्माभिः कर्तुं शक्यते। कविः तत्र एकं वैशिष्ट्यं सः कथयति शालग्रामशिलाः न तु प्रारम्भिक अवस्थायाम् एवं भवन्ति। पश्यन्तु अत्र कथं व्यङ्ग्यम् अस्ति। एकः शिशुः सः प्रारम्भतः विद्वान् नास्ति अथवा प्रारम्भिक अवस्थातः सः मूर्खः नास्ति। तस्य यथा गठनं भवति तथैव तस्य भविष्य जीवनं भवति। शालग्रामशिलाः येन येन मार्गेण आगच्छन्ति स च मार्गः भवति पवित्र मार्गः। गंगायाः स्रोतस्विनी या गंगा भवति, परम पवित्रता या गंगा भवति, भारतवर्षस्य प्राणभूता या भवति, तस्याः स्रोतसी प्रवाहमानः प्रस्तरखण्डः कदापि तत्र सामान्य प्रस्तरो भवति वा? कदापि न भवति। अतः कविः कथयति पिता तथा माता तथा च अन्ये ये सामाजिकाः सन्ति तेषां तत्र लघु लघु बालकेषु अथवा शिशूनां कृते गुरुदायित्वं वर्तते। अतः कथयति स्रोतसी बहुदूरमागता यथा स्रोतः यथा तावत् तत्र मार्गः भवति तथा कश्चन शिशुः शनैः शनैः अग्रे गच्छति। मार्गः यदि कलुषितः तर्हि शिशोः जीवनम् अपि अत्यन्तं कलुषितं भवति, अत्यन्तं दुःखदं भवति। मार्गः यदि पवित्रतः मार्गः तर्हि शिशोः जीवनम् अत्यन्तं सुन्दरं भवति। एवमेव जलस्रोतसी प्रवाहमानतायाः कारणात् शिलानाम् एवं तावत् शालग्रामरूपताम् अस्माभिः द्रष्टुं शक्यते। अत्र भारतीय संस्कृतिं स्मरति कविः कथयति गृहे गृहे किमर्थं शालग्रामस्य पूजा, किमर्थं मन्दिरे भगवतः श्री जगन्नाथस्य मन्दिरं भवतु, श्री रामनाथस्य मन्दिरं भवतु वा बद्रीनाथस्य मन्दिरं भवतु अथवा श्री द्वारकानाथस्य मन्दिरं भवतु, सर्वत्र शालग्राम पूजायाः किं वैशिष्ट्यं? तदेव वैशिष्ट्यं सः कथयति। शालग्रामः हिमालयात् उत्पन्नः सः प्रस्तरखण्डः, गङ्गायां सः मार्जितः, गण्डकी तीरे पुण्यात्माः ये पुण्यात्मपुरुषाः ये भवन्ति तेषां करकमलात् सः संगृहीतः प्रस्तरः। अतः तादृशस्य प्रस्तरस्य पूजा न भवति। किं तावत् ग्रामे स्थितस्य पर्वतस्य प्रस्तरस्य पूजा भवति वा? कदापि न भवति। कथयति कविः रक्ताभकिरणेषु उषा ऋतुस्नाता। पश्यन्तु कथम अलंकार प्रयोगः। रक्ताभकिरणेषु उषा ऋतुस्नाता शालग्रामा दूरं पलायितः उषसो विस्तारित केशरासौ आकाशो विलीनः सूर्यः आकाशे विलीनः सूर्यः संकेतहीनः ऊर्ध्वश्वासः शालग्रामशीलाः क्लान्त्या नदीतीरं गताः तासां गानं श्रुत्वा श्रुत्वा ब्रजसुन्दर्यः। ततः दर्शनतः अनन्तरं सः पुराणं प्रति आगच्छति। ब्रजसुन्दर्यः श्रीकृष्णलीलां स्मरति, गोपलीलां स्मरति। कविः कथयति ब्रजसुन्दर्यः निकटमागताः नद्याम् इदानीम् आशा कमलस्य अव्यक्त सुरभिः सलिलोद्ग धूम विस्तारो व्रजाङ्गनाः पथभ्रष्टाः तासां कलशाभ्यन्तरम् इदानीं शालग्रामाः प्राप्ताः। तर्हि ब्रजसुन्दर्यः यदा गच्छन्ति तत्र जलम् आनयन्ति, जलाहरणं कुर्वन्ति, तदानीं शालग्रामाः तेषां घटे पूर्णघटे समागताः वर्तन्ते स्नानगीतिरताः। ते च शालग्राम प्रस्तरखण्डाः सम्प्रति स्नानगीतं कुर्वन्ति। यतः भगवतः कृष्णस्य प्रियस्थानं भवति तत्रैव गोपिकाः भवन्ति एव। गोपिकानां साक्षात् तत्र कुचमण्डनं तत्र धारणं करोति सम्प्रति शालग्रामशिला। इतोपि कवेः भावनां पश्यन्तु। दर्शनं स्वीकृत्य पुराणे आनीय तादृशं चिन्तनं प्रापयति। एतादृशं चिन्तनम् अस्ति इति हेतोः खलु सः साहित्य अकादमी पुरस्कार पुरस्कृतः कविः। एवं कविः कथयति मुखेचन्द्रं परिधाय। तत्र मुखेचन्द्रं परिधाय इति कश्चन अत्यन्तम् अतीव अत्र प्रेमः वर्तते, अत्र शृङ्गारः वर्तते। कविः कथयति विरह वेदनाम् अत्र द्रष्टुं शक्यते। हृदयं श्मशान भूमिः यत्र ज्वलति इच्छानां नित्यचितानलः कामना पूर्णा इति यो वदेत् तेन कदाचित् न श्रुतम्
काच गवाख्यस्य परपारे रहस्यमयं तन्निसार्धगितं यस्य श्लेषमयो गायकः कदा वृक्षशाखायां कदा पुनः समय समक्षं न तजानेर्वयसः स्कन्दे कदा पुनः पारिजात पराजित नायकस्य पतित शरीरे हृदयं श्मशान भूमिः तथापि कदाचित् कापि सुकन्या मुखे चन्द्रं परिधाय अदम्य यौवनमयं शरीरं च धृत्वा हस्तद्वय स्थितेन ज्वलदीपालोकेन श्मशान समग्रं स्वप्नैः सिञ्चति इति विरहिणी नायिका नायकं स्मरति विप्रलम्भ शृङ्गारेण। अत्र काव्ये बिंब यथा आचार्यः बुद्धेश्वर षडङ्गी महोदयः उक्तवन्तः बिंब विधान धारा अत्र वर्तते। बिंबस्य एकं गुरुत्वपूर्णं स्थानम् अस्माकं संस्कृत साहित्ये वर्तते। एकम् उदाहरणं मया स्मर्यते। पवने तत्र पद्मगन्धः जले सूर्य सिन्दूरं दूरस्थस्य मम च हृदये सिन्दूरझरः। सूर्यबिंबं सूर्यस्य बिंबं स्मरति यथा तावत् नैष्ठिर्यचरिते एवमेव भासकाव्येषु विशेषतया बिंब प्रयोग अस्माभिः द्रष्टुं शक्यते। किं तावत् बिंब लक्षणं स्मर्यते आचार्य राहास विहार द्विवेदी महोदयानां नव्य काव्य तत्त्वमीमांसा ग्रन्थस्य एकं लक्षणं कथयति आलङ्कारिकः द्विवेदी महोदयः। काव्य सृष्टिक्षणे कर्तुस्थिते नानानुभूतयः कल्पनाम् अधिरोहन्त्यो वैखरी व्यक्तिबिम्बिताः भावकेन्द्रित संस्कारात्ता भावावेष्टिताः समाः प्रत्यक्षमिव दृश्यन्ते काव्यबिम्बः सकथ्यते। तर्हि भावं कथं काव्यबिम्बरूपेण तत्र स्थानं ददाति यथा उक्तमस्ति इमेजेस् आर् रिप्रेजेण्टेशन् and animate and inanimate objects. The word will be employed to donate any artificial representation of any person or thing. That is bimba. It is a figure of speech ityapi kechana vadanti. C.D. Lewis kathayati, the poetic image is a picture made out of words. It's an idea. It is releasing a special poetic emotion to the reader. अतः तादृशं बिम्बं कवेः काव्ये कथमस्ति इति एकम् उदाहरणं मया अत्र दातुं शक्यते। तब विरहे नाहं प्राप्तुं यते निघञ्चारण्यस्य एकान्तताम् अद्वैतानुभवस्य निबिडताम् तब विरहे स्वीकर्तुं इहे ममाधरे नीलपद्मदलस्य निरिहतामपि च निःशब्दमुहूर्तानाम् इतिहासस्य उपरि नयनजलवर्षण क्षणं त्वां च द्रष्टुमिच्छामि गभीर समुद्रस्य शान्तां सुप्तिमिव या। अत्रैव बिम्ब एवमेव तदानीम् आत्मानो गभीरतायां विस्मरति कस्मै अपि प्रदत्तां नग्नां प्रतिश्रुतिं प्राचीनं संकेतस्थानम् अनागत डिम्भकानां ललितमुखराणि नामानि च इति तब जबाधर मन्मय रेखासु इति ग्रन्थे तटस्थ इति पद्ये एतादृशं पद्यम् अस्माभिः प्राप्तुं शक्यते। आजीवनं जीवन जंजाले व्यस्तः मानवः तादृशस्य मानवस्य स्थितिः कीदृशी वर्तते। सर्वेपि मनुष्याः अस्मादृशाः सुखिनः न सन्ति, अनेके सन्ति दुःखेन कालं यापयन्ति। कविः तेषां कृते शब्दब्रह्मं स्मरति। कविः कथयति यः कोऽपि मानवः भवतु नाम यदि शब्दब्रह्म आश्रितो भवति मनुष्यः तर्हि तस्य जीवने समस्या न भवति। अत्र कविः तत्र ध्वनिः स्थापयति। कथं कथयति परित्यक्त मनसः कंदरे हे ईश्वर त्वम् अभवः नील नील अनन्ताकाशस्य महिमा यस्मिन् नीलिमा मे मनो नदी करकाघात क्षताक्त हृदयस्य सीमा। एकः मनुष्यः अतीव पीडितः अस्ति विविध दुःखैः तत्र आध्यात्मिक भवतु आदि भौतिक भवतु अथवा आदि दैविकं वा भवतु दुःखं तत्र दुःखे पीडितः मनुष्यः यदा देवं स्मरति तदानीं सः अन्तिम अवस्थायां चिन्तयति मन्दिरस्य कुबेरमूर्तिः कश्चन तत्र सः अन्तिम अवस्थायां चिन्तयति मया किं कृतं जीवने भ्रष्टाचारः कृतः बहु तत्र अनैतिकं कार्यं मया कृतम् अस्ति। अनन्तरं जीवनस्य अन्तिम समये यदा सः देवं स्मरति तदानीं देवमन्दिरस्य तत्र चित्रफलकं कथयति मन्दिरस्य कुबेरमूर्तिः माम् अभिज्ञाय हसति। सः हसति कुबेरमूर्ति भवान् किं कृतवान् स्वजीवने इदानीं शान्तिम् इच्छति। जीवने शान्तिं प्राप्तुं भवता किमपि करणीयमासीत् भवता किमपि न कृतम्। अतः कथयति माम अभिज्ञाय हसति जीवने में लाभापेक्षया क्षतिर्विपुला इति दर्शयति। तदाहं मनसि हसामि हृदये सूर्यास्तं करे धृत्वा कस्य वा लाभस्य शक्तिरस्ति कर्तुं सूर्योदयम्।
अतः यः यथा जीवनं यथा कर्म तथा फलम् इति अस्माभिः यत् श्रुतं तदेव अत्र कविः तत् रहस्यम् अत्र प्रतिपादयति कविः। भवन्तः कदाचित् शून्यमेघगानं पठन्तु। अत्र तु सर्वम् अस्माभिः वक्तुं न शक्यते, प्रायः समयः सञ्जातः इति मन्ये, इतोपि 10-15 निमेषेषु समापयामः इति चिन्तयामि। अतः तत्र अहं सामान्यतया वदामि एतत् सर्वं स्थालिपूलाकन्यायेन, भवन्तः एतत् पठन्तु, अनन्तरं तस्य कवेः यत् दार्शनिकं चिन्तनं वर्तते तद् भवन्तः ज्ञातुं प्रभवन्ति। कविः न तु केवलं दार्शनिकः, न तु पौराणिकः, न वा समाजतत्त्वस्य सुरक्षा दिशि तस्य चिन्तनं, सः एकः विशिष्टः ऐतिहासिकः। विविध ऐतिहासिकं स्थानं गत्वा तस्य इतिहास तत्त्वस्य तत्र वर्णनं स्वकाव्ये वर्तते। महेंजोदार भवतु, हर्पा तत्र भवतु, अथवा अस्माकं बोधगया भवतु, एवं बहुविधं तत्त्वम् अस्य काव्ये वर्तते। यथा काव्यप्रकाशकारेण उक्तमस्ति अस्माकं मम्मटाचार्येण, शक्तिर्निपुणता लोकशास्त्रकाव्याद्यवेक्षणात् काव्यज्ञशिक्षयाभ्यास इति हेतुस्तदुद्भवे। अतः तदेव सः कथयति यत् लोकशास्त्रकाव्याद्यवेक्षणात् विविध लोकशास्त्राणाम् अध्ययने कवेः रुचिः वर्तते। अतः सुवर्णा कोणार्क कन्या इति एका कविता, तत्र कोणार्कस्य यत् वास्तवं चित्रं कविः वर्णयति। उत्कलप्रदेशस्य अर्कक्षेत्रस्य प्रसिद्धं मन्दिरं भवति कोणार्कमन्दिरं, सूर्यमन्दिरं। सम्प्रति नष्टप्रायं तन्मन्दिरं। सम्प्रति तादृशस्य मन्दिरस्य सुरक्षायै न कोऽपि तथा दत्तचित्तः आसीत् तदानीम्। इदानीं तु सा समस्या नास्ति, सर्वेपि सुरक्षायै दत्तचित्ताः, परन्तु तदानीन्तनसमयस्य या स्थितिः आसीत्, विशेषतया मोगल जनानां शासनकाले या स्थितिः आसीत्, इदानीं तस्याः स्थितेः स्वरूपं वयं पश्यामः। कोणार्कस्य कीदृशी स्थितिः कविः कथयति। एकदा त्वं वदनासिः यद् अहं सैव कोणार्ककन्या, या मन्दिरस्य पश्चिमकुड्यं परित्यज्य नित्यं तव स्वप्नोपवने वसतिमकरोत्। अधुना मम प्रस्थानात् परं कोणार्कस्य प्रेमिका चन्द्रभागा यथा चन्द्रशून्या। पश्यन्तु कवेः मनसि कीदृशं दुःखं भवति। कोणार्कस्य प्रेमिका चन्द्रभागा अद्य चन्द्रशून्या, नायिका अद्य नायिका शून्या वर्तते। केवलं कोणार्कस्य प्रतिफलनमेव अस्ति, चित्रं वर्तते, न तु तावत् प्राणाः, न तु तावत् जीवनं तत्र सन्ति, जीवनं तत्र वर्तते कोणार्के। अत्र कोणार्कस्य गाथा वर्णिता। मया एकः उपन्यासः उत्कल ओडिया भाषया उपन्यासः पठितः, प्रतिभाराय पद्मश्री प्रतिभाराय महाभागायाः शीलापद्मम् इति एकः उपन्यासः। अत्यन्तं तत्र यदा यदा तादृशम् उपन्यासं वयं पठामः अवश्यं रोदनं कुर्मः। भवन्तः यदि कदाचित् इच्छन्ति तर्हि तत्र शीलापद्मं पठन्तु, अवश्यं रोदनं करिष्यन्ति। कीदृशं दुःखं कोणार्कमन्दिरेण प्राप्तम् अस्ति जीवने, सर्वं तत्र वर्णितं। न तु केवलं मन्दिरं, तत्र मन्दिरस्य दुःखं नाम कस्य दुःखं, तत्र ध्वनिः भवति, दुःखं भवति। ये तावत् शिल्पिकाराः, ये चित्रकाराः तादृशं मन्दिरम् अत्यन्तं कष्टेन निर्मितवन्तः, तेषां जीवनं, तेषां दुःखं, तेषां परिश्रमं न कोऽपि, सर्वेपि अभिगणय स्वकीयं कार्यं कृतवन्तः। अतः कविः तदेव चिन्तयति। अनिल दे महोदयस्य एकं पुस्तकमस्ति, अर्कक्षेत्र कोणार्क इति ओडिया भाषया विरचितमस्ति। तत् पुस्तकमपि अत्यन्तं प्रसिद्धं तत्र अत्यन्तं प्रसिद्धिं प्राप्नोति। अतः तादृशस्य पुस्तकस्य सम्यक् अध्ययनं कृत्वा एतैः आचार्यैः कोणार्ककन्या इति कवितां विरचितवन्तः। एवमेव इतोपि 5 निमेषेषु समापयामि, प्रायः समयः सञ्जातः इति चिन्तयामि। कथयति कविः, नयने तव दृष्टः पूर्वरागः। अत्रापि नायिका नायकस्य नयनयोः पूर्वरागं दृष्ट्वा स्मरति। कथयति, तद्दिने तव नयने दृष्टः पूर्वरागः, यदा पद्मपत्रजलबिन्दुषु प्रतिफलिता ममाङ्गुलीयकस्य नवकिरणाः। पुष्करिणी जलमुत्तालं मीना वदन्तियं मुग्ध स्नानवेला, मत्स्यरङ्कः इंगितयति तवाङ्गुली स्पर्शेणाहं पलाशमिव रक्तकपोला। पश्यन्तु अत्र ध्वनिः कथं वर्तते। अतः एतादृशं वर्णनम्, एतादृशम् अत्र सामान्य अतिशयोक्तिः अस्ति। यद्यपि अयं कविः अतिशयोक्ति अलङ्कारे विशेषतया दृष्टिं न ददाति, सः स्वाभाविकं वर्णयति। अत्र विशेषतया कवेः प्रत्येकमपि काव्यं स्वाभाविकं स्वभावोक्ति अलङ्कारं स्पृशति। परन्तु अत्र सामान्य अतिशयोक्तिः केषुचित् स्थलेषु वर्तते। यथा अत्र नायिकायाः अङ्गुलीयकं वर्णयति, पद्मपत्र जलबिन्दुषु सूर्यांशुः प्रतिभाति।
एवं प्रकृति शोभां संयोजयति कविः मीनस्य जलक्रीडां दृष्ट्वा मत्स्यरङ्कस्य यः आनन्दः तादृशं शोभाभुक्तिमपि अलङ्कारमपि अस्माभिः अत्र द्रष्टुं शक्यते। एवं शृङ्गारस्य विविधं तत्त्वम् अस्माभिः शृङ्गारस्य तत्र 64 कलाः कामकलाः याः वर्तन्ते ताः कामकलाः अत्र भवन्तः अत्यन्तं स्पष्टरूपेण द्रष्टुं प्रभवन्ति। यद्यपि तत्र दर्शनं वर्तते परन्तु सर्वत्र शृङ्गारे दर्शनं पूरितं वर्तते अस्य काव्ये, तदेव अस्य वैशिष्ट्यं भवति। एवमेव नेत्रप्रान्तनिस्पन्दसमयः इति यत् काव्यं यति कविता ग्रन्थः कविता संकलनं तत्र तु भाषा प्रौढा भवति। अस्य केषुचित् ग्रन्थेषु कासुचित् कवितासु भाषा सरला भवति, कुत्रचित् भाषा प्रौढा भवति। यथा अयं नेत्रप्रान्तनिस्पन्दसमयः भाषा प्रौढा विषयोऽपि गम्भीरः। एवमेव विषय उपस्थापने कवेः गम्भीरतां द्रष्टुं शक्यते। नाम कवि अहं तु चिन्तयामि कवेः भावना यस्याम् अवस्थायां यथा भवति तस्य काव्यमपि तथा भवति। यतः नेत्रप्रान्तनिस्पन्दसमयः तस्य द्वितीयं काव्यं, तृतीयं काव्यं भवति कविता संकलनं भवति शून्यमेघगानं। परन्तु नेत्रप्रान्तनिस्पन्दसमयः यथा अधुना प्रसिद्धिः नास्ति ततोपि अधिकतया तत्र प्रसिद्धिं प्राप्नोति शून्यमेघगानं। परन्तु अहं चिन्तयामि नेत्रप्रान्तनिस्पन्दसमयः तस्य एकं प्रसिद्धं काव्यं भवति। एतदपेक्षया केचन महान्तः मया रमाकान्तरथमहोदयानाम् एकम् अभिभाषणं श्रुतं। श्रीराधा इति तेषां ओडिया काव्यम् अतीव प्रसिद्धं। ते वदन्ति तदपेक्षया मम प्रसिद्धं भवति अन्यदेकं काव्यम्। अतः कवेः दृष्ट्या किं प्रसिद्धं, पाठकस्य दृष्ट्या किम् उत्तमम्, एवमेव सामाजिकस्य दृष्ट्या किं समीचीनं स च विचारः स्वस्वहृदि एव भवति। एवमेव अत्रापि विशेषतया कविः कथयति अहमद्य मन्दिरे काकिनी निशार्दभक्ता तव पद्मदल शोभितौ पादौ चुम्बितुम् अधरोद्यता प्रियदेव पश्य मम वक्षसि ससर्प पुष्पाणां मोहक्रीडा पश्य मम हस्ताञ्जलौ तव कृते च त्रिबलिगत सिंहरणं दधतश्च व्रीडा। अत्र संभोगशृङ्गारः अत्यन्तं वैशिष्ट्यं धरति। इदानीम् अहम् अन्तिमं पद्यं श्रावयामि, अत्यन्तं भावगर्भकं पद्यं। तत् अहम् उक्त्वा मम वाणीम् अत्रैव अहं विरमामि। तत्र कथयति पद्यं यत् स्वनर्तकी समुद्रवेलाभूमौ एकस्याः नायिकायाः वर्णनं करोति कविः। महोदधि भगवतः श्री जगन्नाथस्य अत्यन्तं प्रसिद्धं स्थानं, परन्तु तत्रापि कथं कलुषिता, तत्रापि कथं कालिमा प्रविष्टा। कविः कथयति कदा कदा त्वं शशिशोभना, अत्र नायिकाम् उद्दिश्य कथयति कदा कदा त्वं शशिशोभना सुतरला राका भूत्वा कस्य दीनस्य शून्यचषके आत्मानं भरसि पुनः कदा मदिरा भूत्वा कस्य दिग्भ्रष्टस्य नयने अधरे वक्षसि च आत्मानं प्रलेपयसि। एका नायिका जीवनं जीवितुं सा किं करोति, तत्र समुद्रस्य तटे अट्टशुलः यः वर्तते, होटेल्स् वर्तन्ते, तत्र गत्वा मद्यं ददाति, नृत्यं करोति, रङ्गमञ्चे नृत्यं करोति काले सायं समये। तदेव कविः कथयति यत् कदा कदा त्वं शशि, अत्र शशिशोभना पदं प्रयुज्यते, नाम सा नायिका तु उत्तमा भवति, परन्तु समयस्य तथा तत्र बन्धति येन सा नायिका सुतरला राका भूत्वा कस्य दीनस्य आत्मानं भरसि पुनः कदा मदिरा भूत्वा कस्य दिग्भ्रष्टस्य नयने वक्षसि च आत्मानं प्रलेपयसि। प्रत्यूषं तावदृश्यं नृत्यं निरह प्रेमिणां नयनेषु खण्डवं दह अनायत्त पादयुगलेन कोऽपि महोदधीतीरे सूर्योदयं द्रष्टुम् अग्नि भवति। तदानीं तस्मिन् समये केचन तीर्थयात्रिणः महोदधी तीरे भगवतः सूर्यस्य अस्तकालं तत्र अस्तिमं सूर्यम् अस्तं यः गच्छति सूर्यः, तादृशं सूर्यं द्रष्टुं यदा केचन अतीव तत्र आनन्देन सन्ति, एषा नायिका तदानीम् आत्मानं विक्रयणं करोति।
पुनः कोऽपि तत्रैव रङ्गशालायाम् आसन्दिकायां सुप्त्वा तव सायं शोभादयं प्रतिपालयति। रङ्गशालायां तत्र मधुकुप्यः यत्र तत्र त्वयि समर्पिताः कर्गदमुद्राः। जनाः यदा मद्यपानं कुर्वन्ति तदानीं धनमपि तत्र प्रयच्छन्ति याः नायिकाः भवन्ति। तदेव कथयति यत्र तत्र त्वयि समर्पिताः कर्गदमुद्राः सम्मार्जकः प्रभाते आगत्य। एवं रात्रि गता प्रभातकालः नायिका कुत्रापि गता, यः मद्यपः सोऽपि कुत्रापि गतः प्रभातकाले समागतः सर्वं सम्मिल्य समुद्रवेळाभूमौ क्षिपति रङ्गशालाया दिबान्ध चयनशीलाः कृष्णकम्बलाः निद्रायाम् आत्मगीतिं गायन्ति। गतरात्र्याः रसभर नृत्य प्रशंसया नृत्यन्ति पतन्ति उत्तिष्ठन्ति च द्विप्रहरे त्वं चन्द्रशालायां गोदावरी विर्धा कवरीं सूर्ययसि। योगो प्राणायाम मुद्रा विधान पूर्वकं योगेश्वरं दिवा क्रियामं यावत् पूजयित्वा प्रसादं भुङ्क्ते। दिवा प्रहरे पुनः नटराज्यो मूर्ति समक्षं नृत्याभ्यासः। तदा परिचारकाः नृत्यशालायां मदिराकूपीनां कुर्वन्तु। एवं तस्याः जीवनं तस्याः नायिकायाः एकं पुनः द्वितीये दिने किं करणीयं, किमपि पुनः नूतनं करणीयं भवति। स्वकीयं चरित्रं तत्र पुनः अन्यप्रकारेण प्रदर्शनीयं भवति। यतः आगमिष्यति बारंबारं क्रीडा समाना न भवति। अतः कथयति पुष्पाणां च सौरभं प्रतिपयन्ति स्वप्नशीलानां च कृते स्वप्नचित् कुर्वन्ति। अतः स्वकीयं स्वप्नं सम्पूर्णतया दूरीकृत्य अन्यस्य आत्मानं विसर्जयति। तादृशीं नायिकां सम्मानयति अत्र कविः। कवेः काव्येषु बहुविधं गुरुत्वपूर्णं सहृदयता वर्तते, तथा च जीव प्रकृति संबंधः वर्तते। विशेषतया कविः प्रकृति प्रिय। पुस्तकेषु अपि भवन्तः पश्यन्तु, कविः उपविशति अत्र एकम् इदं भवति शून्यमेघगानं पुस्तकं। प्रकृति क्रोडे यत्र प्रान्त निस्पन्द समयः तत्रापि प्रकृतिः, तत्र विशेषतया प्रकृतिः अत्र द्रष्टुं शक्यते विश्वभारती विश्वविद्यालयस्य। अतः प्रकृतिचिन्तनमपि भवति। जीवनस्य सुखं, जीवनं सुखमयं भवतु इति कवेः आह्वानं। कवेः वैशिष्ट्यं काव्यत्रयाणामपि काव्यानां वैशिष्ट्यं भवति जीवनं सुखमयं भवतु। अतः तादृशं सुखमयं जीवनं यः चिन्तयति कविः आचार्यः अरुणरञ्जनमिश्रः, तस्य महोदयस्य जीवनमपि सुखमयं भवतु इति उक्त्वा सर्वेषां कृते अहं प्रणामाञ्जलिं समर्पयामि। जयतु जयतु संस्कृत। बहु सुंदरेण सुंदर उपस्थापनं भवति। अत्र भवतः यथा भवन्तः अत्र अरुणरञ्जन मिश्र महोदयानां काव्ये गवेषणाधारा इति विषयं उद्धृत्य अत्र उपस्थापितवन्तः। सर्वं स्पष्टतया भवन्तः अत्र उपस्थापितवन्तः। आदौ भवन्तः तत्र जन्म 1959 ख्रीष्टाब्दे उत्कलप्रदेशे वर्धामण्डले अभवत्। लक्ष्मीधर मिश्रः तेषां पितृचरणाः, पंकजिनी मिश्र महोदयाः तेषां मातृचरणाः, अपि च तेषां गुरवः आसन् VN झा, येषां तत्र तेभ्य न्याय व्याकरण शास्त्रम् अस्माकं कविः अधीतवान्। तत्र कवेः तत्र काव्यत्रयं भवन्तः अत्र उपस्थापितवन्तः। नेत्रप्रान्ते निस्पन्द समयः, तव जबाधरा मनमय रेखासु, कोरोना कम्पशतकं, शून्ये मेघगानम् एवं प्रकारेण अपि च एतद् अतिरिक्तं तेषां बहूनि काव्यानि सन्ति, अपि च पुस्तकानि सन्ति। भवन्तः अत्र अस्मिन् विषये उपस्थापितवन्तः, यतोहि अस्माकं विषयः वर्तते तत्र गवेषणाधारा। यतोहि भवान् एव स्वयं तत्त्वावधारकरूपेण अत्र कार्यं करोति। तत्र अरुणरञ्जन मिश्रस्य संस्कृतं प्रति अवदानम् अस्मिन् विषये कार्यम् इदानीं भवति।
तत्र भवन्तः उक्तवन्तः प्रसिद्धेः वा कवेः प्रसिद्धेः कारणं द्वयम्, तत्र कवित्वम् अपि च व्यक्तित्वम्। अतः अत्र कवेः व्यक्तित्वम् अपि व्यक्तित्वस्य अपि प्रधान प्रसिद्धेः कारणम् अस्ति इति भवन्तः अत्र उपस्थापितवन्तः। पुनश्च केन्द्र साहित्य अकादेमी पुरस्कारेण पुरस्कृतः शून्य मेघगानं कवेः यद् संकलनं कविता संकलनं वर्तते। यतोहि छन्दोरहितं काव्यं माने ऐदं प्राथम्येन पुरस्कारेण पुरस्कृतः अकादेमी पक्षतः। पुनश्च अस्माकं कवि अरुणरञ्जन मिश्र महोदयः इदानीं सेवानिवृत्तः शान्तिनिकेतनतः। तेषां बौद्ध साहित्ये महत् अवदानम् अस्ति इति भवन्तः उक्तवन्तः। पुनश्च तत्र रवीन्द्रनाथ ठाकुर महोदयानां ते महोदयानां प्रभावः काव्यप्रभावः तेषां काव्ये अपि परिदृश्यते। अर्थात् रवीन्द्रनाथ ठाकुर महोदयानां काव्यशैलीं ते अनुसृतवन्तः। तत्र कवेः काव्ये जीवनस्य वास्तविकता वर्तते, अर्थात कवि जीवनस्य वास्तविकतां प्रदर्शयति। प्रेम्णः वास्तविकं स्वरूपं किम् अस्मिन् विषये तत्र वैदिककालात् आरभ्य इदानीं यावत् प्रेम्णः स्वरूपम् अत्र कविः वर्णयति तस्य काव्ये। अतः प्रेम्णः वैशिष्ट्यं तस्य काव्यस्य अपरम् एकं वैशिष्ट्यं भवितुम् अर्हति। तत्र गवेषणा धारा अस्मिन् प्रसंगे भवन्तः यथा उक्तवन्तः तत्र यूजीसी इत्यस्य तत्र साहित्यिकम् अध्ययनम् आलङ्कारिकम् अध्ययनम् एतत्तु भवति, परन्तु इदानीं गुरुत्वं प्रदीयते तत्र सामाजिकम् अध्ययनं भवतु इति, पुनश्च सांस्कृतिकम् अध्ययनं भवतु इति। अत्र कवेः काव्यं यदि वयं परिशीलयामः तत्र यथा सामाजिक गुरुत्वं सांस्कृतिक गुरुत्वम् अत्र परिलक्ष्यते। इति हेतोः यदि छात्राः अरुणरञ्जन मिश्र महोदयानां काव्ये गवेषणं करिष्यन्ति, मन्ये तत्र विषयाणां वैशिष्ट्यं ते सम्यक् अवगन्तुं पारयिष्यन्ति इत्यत्र नास्ति सन्देहस्य लेशः। पुनश्च एषां काव्ये अलङ्कारध्वनिः परिदृश्यते, यत्तु एषां काव्यस्य वैशिष्ट्यं तत्र शालग्रामकवितातः भवन्तः सम्यक् उद्धृत्य उपस्थाय अत्र भवन्तः सम्यक् आलोचितवन्तः। तत्र न केवलं साहित्यं तत्र दार्शनिकतत्त्वं पुराणतत्त्वम् अपि च अत्र विद्यते। विरह वेदना शृङ्गारः वर्तते, विप्रलम्भ शृङ्गारस्य प्राधान्यम् अत्र दृश्यते। पुनश्च तेषां काव्ये बिम्बस्य प्रयोगः वर्तते, तथा बिम्बस्य लक्षणम् अस्मिन् विषये भवन्तः अत्र उपस्थापितवन्तः। पुनश्च एते महोदयाः ऐतिहासिकं तत्त्वम् आधारीकृत्य तत्र पद्यानि वा काव्यानि रचितवन्तः। यथा उदाहरण प्रसंगे भवन्तः उक्तवन्तः कोणार्ककन्या इति, तत्र नायिकायाः अंगुरीयक वर्णना प्रसंगे तत्र शोभाभक्ति अलङ्कारस्य प्रयोगः भवति। अपि च यतोहि भवन्तः आदौ उक्तवन्तः अतिशयोक्ति अलङ्कारस्य प्रयोग अस्मिन् एतेषां काव्ये न दृश्यते, परन्तु मध्ये मध्ये कदाचित् अतिशयोक्ति अलङ्कारोऽपि दृश्यते, अत्र भवन्तः उक्तवन्तः। पुनश्च नेत्रप्रान्ते निस्पन्द समय इति काव्ये भाषा प्रौढता कथं वर्तते अस्मिन् विषये अपि भवन्तः उदाहरणमाध्यमेन अत्र उपस्थापितवन्तः। यद्यपि नेत्रप्रान्ते निस्पन्द समयः भवति द्वितीयं काव्यं, समुद्रतीरे कथं नायिका किं करोति, कथं अन्यस्य कृते मदिरां यच्छति, नृत्यति, आत्मानं विसर्जयति, अस्मिन् विषये तेषां कवितासु तत्र ध्वनिः वर्तते। अत्र जीवनस्य जीवप्रकृतेः सम्बन्धो अपि विद्यते अरुणरञ्जन मिश्र महोदयानां काव्ये। अस्मिन् विषये भवन्तः उक्तवन्तः। प्रकृतिकविः वा प्रकृतिप्रियः कविः अस्माकं कविः अरुणरञ्जन मिश्र महोदयः। जीवनं सुखमयं भवतु, तेषां प्रति काव्ये एतद् भवति वैशिष्ट्यम्।
अर्थात परिशेषे भवन्तः यथा उक्तवन्तः तेषां जीवनमपि सुखमयं भवतु वयं सर्वे प्रार्थनां कुर्मः। अतः भवन्तः सम्यक् रूपेण अत्र अरुण रञ्जन मिश्र कृतिषु गवेषणाधारा इति विषयम् अत्र उपस्थापितवन्तः। अतः अत्र ये सर्वे गवेषकाः मार्गनिर्देशकाः सन्ति तेषां महान् उपकारः भविष्यति, अत्र नास्ति सन्देहस्य लेशः। इति हेतुः व्यासश्री परिवार पक्षतः अहं साधुवादं कृतज्ञतां विनिवेदयामि। अत्र अस्माभिः सह बहवः शोधछात्राः मार्गनिर्देशकाः सन्ति। यथा अत्र अस्माकं रायगंज विश्वविद्यालयतः संस्कृत विभागस्य विभागीय प्रमुखाः अतनुआढ्य महोदयाः सन्ति। तत्र धर्मानंद राउत महोदयाः विशिष्टाः साहित्यिकाः लाल बहादुर शास्त्री केन्द्रीय संस्कृत विश्वविद्यालयतः अत्र संयोजिताः सन्ति। डॉक्टर सुनेली देई महोदयाः गंगाधर मेहर विश्वविद्यालयतः अत्र संयोजिताः सन्ति। दुर्गा शरण रथ महोदयाः तत्र शृंगेरीतः अस्माभिः सह संयोजिताः सन्ति, ये कार्यक्रमस्य आदौ वैदिक मंगलाचरणं कृतवन्तः। झारखण्डतः गतिकृष्ण पाणिग्राही महोदयाः, पुनश्च जी.एस. चौधरी महोदयाः तत्र बिहार प्रदेशतः संयोजिताः सन्ति। नारायण नम्बूदिरी महोदयाः केरलतः, अस्माकम् आचार्यः प्रमोद चंद्र मिश्र महोदयाः अत्र संयोजिताः सन्ति। अपि च संस्कृत एक्सप्रेस नाम्ना ख्याताः प्रोफेसर सत्यनारायण आचार्य महोदयाः अस्माकं समेषां मार्गप्रदर्शकाः, ते अपि अत्र आदौ प्रथमतः सर्वं श्रुतवन्तः। इति हेतुः तेषामपि अत्र अहं साधुवादं धन्यवादं विनिवेदयामि। अत्र एतदतिरिक्तं बहवः शोधछात्राः मार्गनिर्देशकाः सन्ति, तेभ्यः सर्वेभ्यः अहं व्यासश्री परिवार पक्षतः साधुवादं कृतज्ञतां धन्यवादं च विनिवेदयामि। अग्रे भानुवासरे अस्माकं कः कार्यक्रमः भविष्यति, यदि काचित् सूचना वर्तते तर्हि इदानीम् अहम् अनुरुन्धे अस्माकं समन्वयक महोदयान् ते कृपया अत्र उपस्थापयन्तु। आचार्य। अस्तु, धन्यवादाः। प्रशांत कुमार महला महोदयाः सम्यक्तया एव प्रदत्तस्य भाषणस्य सारम् उपस्थाप्य अस्मान् अनुगृहीतं कृतवन्तः। तेभ्यः अपि धन्यवादवाक्यं प्रयच्छामः। आगामिनि भानुवासरे प्रीति पूजारा महोदया राधावल्लभ त्रिपाठिनः काव्ये स्वतन्त्रं चिन्तनम् इति विषयम् उदरीकृत्य एव स्वकीयं वक्तव्यम् उपस्थापयिष्यन्ति। राधावल्लभ त्रिपाठी महोदयाः एव इदानीम् अर्वाचीन संस्कृतस्य पुण्यतमा गंगा इव प्राराजन्ते। यथा अरुण रंजन मिश्र महोदयानां भाषणे तस्य काव्यधारायां नवीनतया चिन्तनं, तथैव राधावल्लभ त्रिपाठी महोदयानामपि काव्ये दृश्यते। अतः तद्विषयम् उदरीकृत्य एव भाषणं भविष्यति। अद्य तु अत्यन्तं सुन्दरं भाषणं, शोभनं भाषणं, विशेषतः नवीनतया ये गवेषकाः सन्ति तेषां कृते उपकारकं भाषणं जातं। कथम् इदानीन्तन कवयः एव पाश्चात्यशैलीम् उदरीकृत्य छन्दोमुक्तं काव्यं विलिख्य यशस्करः भवन्ति, तस्मिन् विषये उदाहरणं भवति अरुणरञ्जन मिश्र महोदयः। अस्तु, इदानीं शान्तिपाठस्य कालः। अस्माकं पण्डा महोदयाः सन्ति प्रायशः अनुरुन्धे, अन्यथा कतिकृष्ण महोदयाः एव शान्तिमन्त्रम् उपस्थापयिष्यन्ति। महोदयः आम्, पण्डा महोदयाः न सन्ति प्रायशः न? अस्तु, शान्तिमन्त्रम् उपस्थापयतु। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिषां गोब्राह्मणेभ्यः शुभमस्तु नित्यं। लोकाः समस्ताः
सुखिनो भवन्तु। ॐ देहु शान्तिरन्तरिक्षं शान्तिः, पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः, वनस्पतयः शान्तिर्विश्वे देवा शान्ति ब्रह्म शान्तिः, सर्वं शान्तिः शान्तिरेव शान्तिः, सा मा शान्तिरेधि। ॐ शान्तिः शान्तिः शान्तिः। नमो नमः। भाईना अनम्यूट म्यूट करन्तु। अत्र फरीदा मोल्ला महोदय अस्ति, सतु सापि वरिष्ठा गवेषिका पंचलहरी जगन्नाथस्य पंचलहरी काव्ये परिवेश सुरक्षोपाय इति विषय मुरारीकृत्य तस्याः एव गवेषणं चलति। अन्येपि प्रायशः बहवः गवेषकाः अत्र दृश्यन्ते। अस्तु, तर्हि इदानीं विश्वकल्याणार्थं शान्तिमन्त्रम् उपस्थापयामः। आगच्छतु। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः जयतु भारतम, जयतु संस्कृतम, जयतु विश्वायनम, जयतु अनुसंधानम। सर्वेभ्यः नमो नमः।